सर्वभूत भवोद्भवम् एष मे सर्वधर्मानां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरर्चेन्नरसदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यत्परायणम् पवित्रानां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययापिता यतः सर्वाणि भूतानि भवन्त्यारियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ नमो भगवते वासुदेवाय ॐ विश्वं विष्णुर्वशत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञोऽक्षरयेव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवपुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टस्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्विकुब्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशशरणं शर्म विश्वरेथा प्रजा भवः अह संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वारिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवाः अमृतः शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्याङ्गो वेदाङ्गो वेदवित्कविः
लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृतकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्रजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगरारिचः अनघो विजयो जेता विश्वयोनिपुनर्वसुः उभेन्द्रो वामनप्रांशुरमोघशुचिरूर्जितः अथीन्द्रसङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरहो माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महादृधृक् महेश्वासो महीभट्टः श्रीनिवासस्थं गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदं पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभप्रजापतिः अमृत्युसर्वदृक्सिंह सन्धाता सन्धिमं स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषोर्निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणि श्रीमान्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रतर्दनः अह संवर्तको वाह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनपावनो नवः कामः कामकृत्कान्त कामकामप्रदप्रभुः युगारिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टशिखं जीनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणप्राणदो वासवानुजः अफाङ्निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः
Ashokastaranastarashurashaurirjaneshwarah Anukulashatavartapadmipadmanibekshanah Padmanabhoravindakshapadmagarbhasharirabhrit Mahardhirudho vridhatma mahaksho garudadvajah Atula Sharabho Bhima Samayagnyo Havir Harihi Sarva Lakshana Lakshanyo Lakshmi Van Samitin Jayaha Viksharo Rohito Margo Hetur Damodara Sahaha Mahidharo Mahabhago Begavan Amitashanaha Uddhavaha Kshobhano Deva Sri Garbha Parameshwaraha Karanam Karanam Karta Vikarta